प्रदो वायुपुत्रो रुद्रो न योजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिव शरव परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्य सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो राम भक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपर विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमा कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वेद्धो युवा तत्त्वं तत्त्वगम्य सखायजः अञ्जनासुनुर्यग्रुग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महर्लोको जनो लोकस्तपो व्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्टफल्गुणप्रियः गोष्पदीकृतवारीश पूर्णकामो धरापतिः रक्षोघ्न पुण्डरीकाक्षशरणागतवत्सलः जानकी प्राणदाता च रक्ष प्राणापहारकः पूर्णसत्यर्पितवसा दिवाकरसम्प्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षघ्नो रामदूतश्च शाकिनी जीविताहरः बुभुकारः तारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुप्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगच्छ्रितो हरिश्रीशो गरुडस्मयभञ्जकः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगच्छ्रितो हरिश्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रसितपुच्छो मितप्रभः ब्रह्मपुच्छ परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थाय चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिव कीर्तिदायकः कीर्तिप्रदश्चैव समुद्रश्रीप्रदः शिवः उदधिक्रमणो देव संसारभयनाशनः वालिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिकालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूप कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्ण कृष्णस्तुत शान्त शान्तिदो विश्वभावनः विश्वभोक्ताथमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊरुत्वगोलाङ्गुलिमाली लाङ्गुलाहत राक्षसः
जगन्मङ्गलद पुण्य पुण्य श्रवणकीर्तनः पुण्यकीर्ति पुण्यगीतिर्जगत् पावन पावनः देवेशो मित्रो मातराम भक्तविधायकः ध्याता ध्येयो जगत् साक्षी चित्ता चैतन्य विग्रह ज्ञानद प्राणद प्राणो जगत् प्राण समीरणः विभीषण प्रिय शूरः पिप्पलाशय सिद्धिदः सिद्ध सिद्धाश्रय काल कालभक्षक पूजितः लङ्केश निधनस्थायि लङ्कादाहक ईश्वर चन्द्र सूर्याग्निनेत्रश्च कालाग्नि प्रलयान्तकः कपिलः कपिशः पुण्यरातिर्द्वादश राशिकः सर्वाशयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मण प्राणदाता च सीता जीवन हेतुकः रामध्यायी ऋषिकेशो विष्णुभक्तो जटिबली देवारिदर्पहा होता धाता कर्ता जगत्प्रभु नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपःसाध्यो महेश्वरः जानकी घनशोकोत्थतापहर्ता पराशरः वाङ्मय सद्रूप कारणं प्रकृते परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्धो यातु धानो यातु धानरि पुप्रियः छायापहारी भूतेषु लोकेश सद्गतिप्रदः बलवङ्गमेश्वर क्रोध संरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पी विश्वेश पुरुहूत पुरन्दरः अग्निर्विभावसुरभाष्वायमो निरतिरेव च वरुणो वायुगतिमान् वायु कुबेर ईश्वरः रविश्चन्द्रकुज सौम्यो गुरु काव्यः शनैश्चरः राहुकेतुर्मरुद्दाता धाता हर्ता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजसेतुबन्धविशारदः स्वाहा स्वधा हविकव्यं हव्यवाह प्रकाशक स्वप्रकाशो महावीरो मधुरो मितविक्रमः
गतिमान् सद्गति पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तरः विपातमा निष्कलङ्कोऽथ महान् महदहङ्कृति खं वायु पृथिवी चापो वः निर्दिक् काले कलः क्षेत्रज्ञ क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मय पुराणश्च खेचरो भूचरो मनुः हिरण्यरन्ध्रः सूत्रात्मा राजराजो विशाम्पतिः वेदान्त वेद्य उद्गीतो वेदांगो वेदपारगः प्रतिग्रामस्थितः सद्य स्फूर्तिदाता गुणाकरः नक्षत्रमालिभूतात्मा सुरभि कल्पपादपः चिन्तामणिर्गुणनिधि प्रजाद्वारमन्नुत्तमः पुण्यश्लोकपुरारातिः मतिमान् शर्वरीपतिः किल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहर सूक्ष्म स्थूल सर्वगति पुमान् अपस्मारहर स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारमोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म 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 पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाशयो गुणमयो बृहत्कायो बृहद्यशाः बृहत्कनो बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितः श्रीशो दिव्यौषधिवशः खगः शाखामृग कपीन्द्रोऽथ पुराणः प्राणचञ्चुरः चतुरो ब्रह्मणो योगी योगी गम्यः परोवरः चतुरो ब्रह्मणो योगी योगी गम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठ पृथिवीपति पतिः अपराजितो जिताराति सदानन्ददैशिता गोपालो गोपतिर्योद्धा कलिः स्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षाश्च मायानिर्मितविष्टपः मायाशयश्च निलिर्पो मायनिर्वर्तकः सुखी सुखी खं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः कलिपावनः रसोरसज्ञ सन्मानोरूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिङ्कारमानगः नेति नेतिति गम्यश्च वैकुण्ठभजनप्रियः
गिरिशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठश्च वनो नारदस्तुम्बुरुहरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धि क्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राज इन्द्रो भूपतिरूढो माली संसारसारथि नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास सहस्राक्ष सहस्रपाता कामजित् कामदहन काम काम्यफलप्रदः मुद्रोपहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिर्मूर्तिमान् महानिधिर्महाभागो महाभर्गो मर्धिदः महाकारो महायोगी महातेजा महातुतिः महाकर्मा महानादो महामन्त्रो महामति महाशमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्भोधिलङ्घन सिद्ध सत्यधर्मा प्रमोदनः जितामित्रो जय सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः सिद्धार्थ सिद्धिदः सिद्धसङ्कल्प सिद्धिहेतुकः सिद्धार्थ सिद्धिदः सिद्धसङ्कल्प सिद्धिहेतुकः सप्तपातालचरण सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्विपोरुमण्डलः सप्ताङ्गराज्यसुखद सप्तमात्रनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंशयः सप्तछन्दोनिधि सप्तछन्द सप्तजनाशयः मेधादकीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखली कवची खड्गी भ्राजिष्णुर्जिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छपुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहशातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्र शतक्रतुः शतमन्युस्तुतः स्तुत्य स्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थी धन्यो सुरारातिः पुण्डरीकाक्ष आत्मभू सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्राम सारथिः
हरिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलसुधनशेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेताघनाशनः कैवल्यदीप कैवल्यो गरुडपन्नगो गुरुः क्लिक्लिरावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःखशातन पवनात्मजः पवन पावन कान्तो भक्ताङ्ग सहनो बलः मेघनादरिपुर्मेघनाद संहृत राक्षसः क्षरोक्षरो विनीतात्मा वानरेश सताङ्गतिः श्रीकण्ठः शितिकण्ठश्च सहाय सहनायकः अस्थूलस्त्वननुर्भर्गो देवसंसृतिनाशनः अध्यात्मविद्यासारशाप्यध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यर्ः सत्यपराक्रमः अञ्जना प्राणलिङ्गं च वायुवंशोद्भवश्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाक्वन्दितसूक्ष्मदर्शनो विजयो जय क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठप्रसन्नात्मा रस्वनासो वृकोदरः लम्बोष्ठकुण्डली चित्रमाली योगविदाम्बरः विपश्चित् कविरानन्दविग्रहो नल्पनाशनः फाल्गुनी सुनुर्व्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रह कुलूखलमुखसिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुश्लिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णु स्थाणुरेव च हरिरुद्रानुकृत्वक्षकम्पनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसीकृतपूर्णः कपालभृत् अनुकूलोक्षयोपायो न पायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्र्यक्षः प्रभुरदृढः अष्टाङ्गयोगफलभू सत्यसन्धः पुरुष्टुतः
श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृकोरञ्जनोध्वजः योगिनी वृन्दवन्द्यः श्रीशत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुर्धृतदण्डो दशात्मकः अप्रपञ्च सदाचारः शूरसेनो विदारकः बुद्धः प्रमोद आनन्दः सप्तजीवपतिर्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभैर्हन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः स्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियः स्वतन्त्रश्च मिखलीडमरुप्रियः लोहिताङ्गसमिद्वहनिः शरतुः शर्व ईश्वरः फलभुक् फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः ऊर्जस्वामी जलस्वामी शूलिमालिनिशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवार सहस्रवदन कविः शाकिनी रागिनी अक्षरक्षो भूतप्रभं जनः सद्यो जातकामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजा सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभुरुग्रश्च कामधुकः